శ్రీవారి కళ్యాణ ఉత్సవం. శ్రియః కాంతాయ కళ్యాణ నిదగే
నిదగేర్తినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్న ఉపశాంతయే. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య శ్రీ మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భారతవర్షే భరతఖండే శతాబ్దే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాస స్వామినః దివ్య సన్నిధౌ అస్మిన్ దేశే వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ శ్రీనివాస స్వామినః ప్రీత్యర్థం మమ గోత్రోద్భవస్య. భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య, ఇప్పుడు మీ పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య, ఇప్పుడు మీ భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం, ఇప్పుడు కుటుంబ సభ్యుల పేర్లు కోరికలను ప్రార్థనలు స్వామివారికి విన్నవించుకోవాలి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం ఇష్ట కామ్యార్థ సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః కరుణాకటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాస స్వామినః కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పణమస్తు.
शुभाङ्ग्रभक्तिन् विदन्वन् शुक्लां बलधरं विष्टं सुवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे देङ्ग्रेकं स्मरामि श्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विकनसे नमः श्रीलक्ष्मीवल्लभारम्भां विकनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां भगवतो बलेन भगवतो वीर्येण भगवतस्तेजा भगवतः भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवानुन्नितां प्राणानागम्य अस्यां श्रोतो श्रीभगवदाग्नगा भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं वसुदेव देवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलनिवासिनः श्रीभूमनीलासमेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्रीवैकानसभगवच्छास्त्रोक्तमार्गेण लोककल्याणार्थक्रियमाण वैवाहिकमहोत्सवकर्माङ्गं सद्योगकर्माङ्गं रक्षाबन्धकर्माङ्गम् औपासनाग्नौ आगारकर्माङ्गं माङ्गल्यर्णकर्माङ्गं प्रधानहोमकर्माङ्गं पादहोमकर्माङ्गं सर्वोपकरणशुद्ध्यर्थं प्रत्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावाचनं करिष्ये आदौ विश्वक्सेनाराधनं करिष्ये अदङ्गं करकाराधनं करिष्ये ओं धारायु सप्तशतमानुशेषो सारात्सारेत्सु परिपूरितेषु अवगणमृताश्रुतां सुरगं सर्मा हितमापस्यवा श्रुतमा शान्ता शन्तमा शुभा श्रुतमा पूता पुतमा पुण्या प्रणतमा मेद्या मेद्यमा अमृता अमृतसाः भूता ब्रह्मपवित्रेण भूता सूर्यस्य रश्मिः ओं एते शतं वरुणगे सहस्रं विघ्निका पाठावता पुरुत्रा तेऽभ्यनुष्टविश्वे देवामजन्तवरस्य हरके पाञ्चभूतिकमवाहयामि जलेवरणमवाहयामि वृथे समवाहयामि रक्ताम्बरमवाहयामि रजस्पतिमवाहयामि वरुणाग्रमः इदमासनं वरुणाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि वरुणाग्रमः पुण्यपुष्पैः पूजयामि वरुणाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि वरुणाग्रमः सर्वोपचारान् समर्पयामि विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं जगापतिं शृङ्गकेतं सुपुष्परथवाहनम् ॐ आग्नेयोगस्मात् प्रजामहेत्तां विश्वे सुधात्तं मगितोऽनुशम्भो स्वयन्त्रदत्तां प्रेषामधीशोपदानामनादिः यामे गस्तां दयतां दधातो पद्माकारमण्डले त्वं शक्सेनमवाहयामि शान्तमवाहयामि हरमवाहयामि अमितमवाहयामि नित्यानभगनमवाहयामि तत्पत्नीं सूत्रोतिमवाहयामि वामे जगामवाहयामि विश्वक्सेनाग्रमः इदमासनं विश्वक्सेनाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाग्रमः पुण्यपुष्पैः पूजयामि विश्वक्सेनाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि विश्वक्सेनाग्रमः सर्वोपचारान् समर्पयामि सुपुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि करुष्म वसुतप्रोक्षतम् अस्तो प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः साम्यन्तघोराणि साम्यन्तपापाणि साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापाणि साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापाणि साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तनागतो विष्णुविचक्रमे पृथिव्या सप्तताभिः इदं विष्णुर्विचक्रमे त्रेधानदते पदं समोढमस्य भागं सुरे त्रीणि पदाविचक्रमे विष्णुर्गोपा अदाभ्यः सोधर्माणि धारयन् विष्णोः कर्माणि पश्यति गतो व्रतानि वस्पसे इन्दः सगज्जस्सखाः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवि वचक्षुराततं तद्विप्रासोऽपि पण्यवो जाग्रवाकं वस्सविन्दते विष्णोर्यत्परमं पदं भद्रं कन्नेभिः शृणुगामदेवा भद्रं पश्येमाक्षविजत्राः स्तरैरङ्गैः सुष्ठुवाकं सस्तनोभिर्वशे मदेवगितं गिदागुः पदमिण्डु सरदो अन्तिदेवागत्रानश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मद्यारीरिषताघुर्गन्तोः अदित्योऽन्तरिक्षमतिर्माता सविता सपुत्रः विश्वे देवादितिः पञ्चजनामतिर्जलवृधिनित्यं यत्पुण्यं नक्षत्रं तद्वर्वीषावभुषं यदा वै सूर्यमुदेति अदनक्षत्रं नयति यवत्सूर्यो गच्छेत् यत्र जगण्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते प्राणानागम्य अस्यां भूतो श्री श्रीनिवाससुमनः वैवाहिकमहोत्सवकर्माङ्गं
पुण्याकणि पुण्यां भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वज्रस्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टो प्राणानागम्य अस्यां शुभतो श्रीश्रिनः सुनामयवागम् पुण्याकणि पुण्याहं स्वस्तिं भवन्तो भ्रवन्तो क्रमणे स्वस्ति पुण्यामस्तिं भवन्तो भ्रवन्तो क्रमणे स्वस्ति पुण्यामस्तिं भवन्तो भ्रवन्तो क्रमणे स्वस्ति प्रध्यास्महव्यै नमसोमसद्य मित्रं देवं तथेगन्नो अस्तु अनुराधानविषा वर्धयन्तः तदञ्जीवमृतस्वीराः प्राणानागम्य अस्यां श्रीमतो श्रीश्रिनः सुनः विवाहमहोत्सवकर्माङ्गं पुण्याकणि पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरचितां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरचितां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरचितां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोगष्टामयापवस्तानभोज्यधातन आपो जनयता जनः पवमानस्वर्जनः पवित्रविदर्शनिः व्यपूता सपनातमां पुनन्तमादेव जनाः पुनन्तमनमोधिकां पुनन्त विश्व आगमः जतवेद पवित्रवदे पवित्रेण पुनाहिमां शुक्रेण देवतीत्यद अग्ने कृत्वा क्रतो कुम्भृणो यत्ते पवित्रमक्षुषे अग्नेवतमन्तरां ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेण च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति दैव्याघात् यस्यै भक्त्वे स्तनुवो भीतपुष्टाः तया समाद्येषो वयज्ञस्यामदगौरगीनां वैश्वानरसविर्मा पुनातो वातप्राणेने शिरोमगोभोः द्यावा पृथिवीपगसापयोभिः वृतावरे यज्ञे मा पुनीतां बृहद्भिः सविदस्त्रिभिः वरजिष्टैर्देवोन्नभिः आग्ने दक्षैः पुनाहिमां येन देवा अपुनतां येनापो दिव्यङ्गसः तेन दिव्येण ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरज्येते त्रिविसम्प्रतकम्बसं सर्वकं सभूतमश्नाति सविदं मातरिष्विणा अवमानीर्यो वज्येते त्रिविसम्प्रतकम्बसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मदोदकम् अवमानी स्वश्चगनी सुदगाहीपयस्वती प्रतिविसमृतोर्सः ब्राह्मणे शब्दकं विधम् अवमानीर्दिशन्तरः इमं लोकमदो अमं कामान् समर्दयन्तुनः देवी देवैः समावृताः अवमानी स्वश्चगनी सुदगाहीकृतस्थितः प्रतिविसमृतोर्सः ब्राह्मणे शब्दकं विधम् येन देवा पवित्रेण आत्मानं प्रदेशदाः तेन सहस्रधारेण अवमान्यः प्रणन्तमां प्राजापत्यं पवित्रं तदोद्यामकं हिरण्मयं तेन ब्रह्मविदोभयं भूतं ब्रह्म पुनीमहे इन्द्रस्सु नीतिसगमापुनातो सोमस्वस्त्यावरुणः समीच्या यमो राजा पुराणाविप्रातमां तदवेदामोर्जगञ्ज्ञापुनातो तच्छन्यो रावणीमहे गातुं विज्ञागां गातुं विज्ञपतगे दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातभेषजं षण्णो अस्तुद्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 प्राच्यां देवार्तजो माद्यगन्तां दक्षिणागां भजमादाः पितरो माद्यगन्तां प्रतीच्यां दिशिगृहा प्रसवो माद्यगन्तामुदीच्यां देस्या भवोषधगो वनस्पतगो माद्यगन्तामूर्ध्वागां दशयज्ञः संवत्सरो यज्ञपधर्माद्यगन्ताम् अधोधराधरैर्नागेभ्यो माद्यगन्ताम् अनोरणीयान् महतो महीयानात्मा गुहागान् निगतो सुजन्तोः तमकृतं पश्यति वेतशोको धातुप्रसादात् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्ताचिदः समिदः सप्त जिह्वान् सप्त किमे लोकाय रुचरन्ति प्राणा गुहासगान् निगताः सप्त सप्तान् अतः समुद्राकरयः सर्वेऽस्मान् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावौषधगौरसाश्च येनैष भूतस्तष्टत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां षड्विप्राणां मगिषो मृगाणां सेनो गृध्रा नागस्य दर्वनानागं सोमः पवित्र मर्त्ये तिरेभन्ने पूर्णाग्रमः वृषक्सेनाग्रमः पुनःपाद्यं पुनर्ग्यं पुनराचरणीयं समर्पयामि यदा सुखं यथास्थानं प्रतिष्ठापयामि सुमनार्थं क्षेमाय पुनरागमन
वीरभद्रमवाहयामि अनन्तमवाहयामि नागराजमवाहयामि शेषाग्रमः इदमासनं शेषाग्रमः वाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि शेषाग्रमः पुण्यपुष्पैः पूजयामि शेषाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि शेषाग्रमः सर्वोपचारान् समर्पयामि ओं स्वस्ति नो आगमेतामस्तु नामकः स्वस्ति देवेन्द्रनर्वणः स्वस्ति पूषा सुरोधातनः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तगे पूर्वामहे सोमं वस्ते भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तगे स्तग आदित्यासो भवन्तु नः विश्वे देवानो अद्यास्तगे वैश्वानरो वसुरग्निः स्वस्तगे देवादुस्तगे स्वस्ति नो रुद्रपात्तं हासः स्वस्ति मित्रावरुणा स्वस्ति पद्ये रेवती स्वस्ति नगीन्द्रश्चाग्निश्च स्वस्ति नो ओदिते कृधि स्वस्ति बन्धा मनोचरेम सूर्या चन्द्रमसा विव पुनर्दताग्नता जानता संगमे महे स्वस्सगनं तार्क्षमरिष्टणे भद्भूतं वागसं देवतानाम् असुरग्नमिन्दसकं समत्सो बृहद्यसोणाविमिवारुहेम अं होमुचमाङ्गिरसङ्गयं च स्वस्यात्रेयं मनसा च तार्क्षं प्रैतवांशरणमृपद्ये सम्भादे शपगन्नोऽस्तु शुभगुं शुभम्
मय्याशीरस्तो मयि देवहूतिः देव्या होतारावणितपूर्वेरिष्टास्याम धर्वासुवीराः उद्गण्यमानमस्य अमेद्यं उपात्मनिर्माणस्य सुमानसन्नो माता पृथिवी तोकसाता तत्सुतुर्वरेण्यं भर्गो देवस्य धीमहि प्रचोदयात् गतप्रतीको गतजो निरग्नेर्गतमस्यान्नं गतप्रशस्वाकृतो वहन्ति गतं शिगतायक्षदेवान् आयुक्ताग्ने हविषाविषाणो गतप्रतीको गतजो निरेधि गतं ते सत्यं तदेव सर्वदक्षादिवम् अवतिरम्यस्वान् देवसवितप्रसवान् तत्सुतुर्वरेण्यं भर्गो देवस्य धीमहि दिगोगोनः प्रचोदयात् ब्रह्मज्ञानं प्रथमं पुरस्तावधीमतस्वरुतो वेद आवः स भूत्न्यापमास्य विष्टादुश्चतुर्स्वः ॐ ब्रह्माणमवाहयामि प्रजातमवाहयामि हिरण्यगर्भमवाहयामि पितामहमवाहयामि ब्रह्मणः सोमाधेनकं सोमो अर्वन्तमासकं सोमा वीरं कर्मण्यं ददातो साधन्यं वितत्यकं ददास्मै ॐ सोमवाहयामि यज्ञाङ्गमवाहयामि इदमासनं ब्रह्मसोमादिभ्यो नमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमादिभ्यो नमः यज्ञपुष्पैः पूजयामि ब्रह्मसोमादिभ्यो नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि ब्रह्मसोमादिभ्यो नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि समप्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्तन्नाकस्य पृष्ठेयमानोऽस्तु सप्तऋषीणागं सुकृतान् मित्रलोकस्तत्रेवं यज्ञं यजमानं च देहि ॐ प्रोक्ष मात्रादादावमादाय पवित्रे स्तो वैष्णव्ये स्तो यज्ञे स्तो वायुपूते स्तो विष्णोर्मणसा पूते स्तो यज्ञस्य पावने स्तः अंतरिक्षागत्वात् पृथिव्यैत्वात् कोषागत्वात् आदित्यव्यञ्जनमसि पूर्णान् वसन्तास्त्रणामि आगस्तं देवेभ्यः विष्णोस्तूपोऽसि इति दक्षिणतो विष्णोस्तूपोऽसि उत्तरतो विष्णोस्तूपोऽसि पश्चिमतो विष्णोस्तूपोऽसि विष्णुमवाहयामि महाविष्णुमवाहयामि सदा विष्णुमवाहयामि कपिलमवाहयामि सुतासि गतासि ददासि कारुणासि स्वान्पत्यो देवेभ्यः छन्दस्वान् पदव्यापो गृह्णातो ब्रह्मन्नवम् यजमानवाचं यच्छान् सोमावप्रणेष्यामि यजमानवाचं यच्छान् प्रणयज्ञं देवतावर्धयत्तन्नागस्य पृष्ठेयमानोऽस्तु सप्तऋषीणागं सुकृताग्नित्रलोकस्तत्रेवं यज्ञं यजमानं च देहि ॐ प्रणगा संविषन्तां ऋषपातान् वेदविद्यागैः दक्षिणप्रणगो ब्राह्मण दीप्तेन प्रजमवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयामि अग्निमवाहयामि सोमवाहयामि अग्निशोमानवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयामि वसूनवाहयामि मृतमवाहयामि रुद्राणवाहयामि आपवुपस्पृश्यामि श्रीविष्णुमवाहयामि रुपस्पृमवाहयामि मित्रमवाहयामि वरुणमवाहयामि आदित्यानवाहयामि अश्विनामवाहयामि पूषणमवाहयामि कृष्णमवाहयामि अग्रे सोमवाहयामि उपासस्वान् देवान् देवानावाहयामि आज्यपात्रे नृपामि इन्द्राय नृपामि ऋभ्यो नृपामि वरुभ्यो नृपामि रुद्रेभ्यो नृपामि आपावुपस्पृश्यामि श्रीविष्णुनृपामि वसुनृपामि पितायुष्नृपामि प्रणायुष्नृपामि आदित्येभ्यो नृपामि अस्यभ्यान्दुष्नृपामि पूष्णयुष्नृपामि कक्षायुष्नृपामि श्री सोमायुष्नृपामि औपासज्ञनृपामि श्रेयेभ्यो देवेभ्यो सर्वदेवेभ्यो नृपामि आज्यं प्रदर्शयामि चरं प्रदर्शयामि अग्ने ज्योतिरसि समिधस्वाहा अमरमशिवार्णमसि अग्निगं लक्षान्तरिता आराधयः तत्युष्टकं लक्ष प्रत्युष्टा आराधयः परिस्थापनात् तच्छिद्यवैतेन सूर्यस्य स्वाहा वाक्परिस्थापनात् तच्छिद्यवैतेन सूर्यस्य स्वाहा देवस्तासवितापनात् तच्छिद्यवैतेन सूर्यस्य स्वाहा कलसम्पूर्णवा समिधो गृहीत्वा मूलाग्राभ्याङ्गदग्गस्पर्शयित्वा अभ्यर्चाम् अक्षताम् आद्य सर्वैः इमामे धेनवः सन्तो इंद्राय नमः अग्नये नमः यमाय नमः ऋतये नमः वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः सहोदसे नमः अजराप्रवे नमः नर्यापसे नमः अन्तरासे नमः यज्ञपुरुषाय नमः अजरमन्यस्व स्वस्तिरमन्यस्व देवसवितप्रसवान् ओम अगन्तयत्नात्मदवेदस्तेनेद्यः समर्दस्व वेद्धबद्धगतास्मान्मुत्तेनान्नाद्येन समेदगस्वाहा वायुव्याधाग्ने गान्तं प्रजापतये स्वाहा नैऋत्याधीशानाय स्वाहा
अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्यग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपौपस्पृश्यां श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्वभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा अक्षते सोमाय स्वाहा उपासनेज्ञाय स्वाहा स्वेभ्यो देवेभ्यो स्वाहा सवदेवेभ्य स्वाहा द्रव्याभिघात्या चलुं सावित्र्या गृहीत्वा चत्वा व्यागते ज्योति ओं भूस्वाहा ओं भवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा स्थिरमगुस्तादेव सवितः प्रासाभिः प्रणनागम्याम् अस्यां शभूतो श्री श्रीनिवासः वैवाहिकमहोत्सवकर्माङ्गमुपासनाग्नो आघारान्ते षोडशप्रायश्चित्तार्थम् अतो देवदेवविष्णावतिर्घोष्ये अविधिर्मुञ्जस्वान् अविधिर्मुञ्जस्वान् स्वस्तिर्मुञ्जस्वान् देवसवितप्रसवान् वों मतो देवा अवन्तनागतो विष्णुर्विचक्रमे पृथिव्यासप्रदाभिस्वाहा इदं विष्णुविचक्रमे त्रेधानदधे पदं समोढमस्यमागं सुरे स्वाहा त्रीणि पदाविचक्रमे विष्णुर्गोपा अधाभ्यः भूधर्मार्धारयन् स्वाहा विष्णोः कर्माणि पश्यति गतो वतानि पस्पसे इन्द्रस्य गज्जस्सका स्वाहा तद्विष्णोः परमं पदकं सा पश्यन्ति सूरयः विवक्षरायुदग्गः स्वाहा तद्विप्रासो विपण्यवो जाग्रवाहं वसविन्दते विष्णोर्यत्परमं पदग्गः स्वाहा ओं भूस्वाहा ओं भवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा अवतेर्मग्गुस्तादेव सवितः प्रासावीः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి ముఖాలు చూచిరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నన కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే నగవులు నగుకొంటా నంటున లేచి కూచుండి కొగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు తగనత్తాలు చూపరి తతితో బాగాలీయరే తగనత్తాలు చూపరి తతితో బాగాలీయరే మొగరు
కస్తూరి ఉండనీయరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పూలీయరే ఆతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానామూర్ధభాగే భూలోకే భువర్లోక సవర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షణ్లోకానాం అధోభాగే మహానాలాగమానస్య పుణ్యరాజస్య దేశస్య సహస్రపణామణిమండలమండితే ఐరావత పుండరీకవామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతీకాఖ్యాష్టదిగ్దంతే షण्डात्तण्डोत्तम्भिते अमरावती तेजोवती संयमनी रक्षोमती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेवपुरी विराजते इन्द्राग्नेयमनिरति वरुणवायुकुबेरगीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकाचलवलगिते लवने क्षुदिक्षिरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुशकृञ्जकसाल्मले पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलय विन्द्यपारिगात्राख्य सप्तकुलपर्वत विराजते भारतकिं पुरुष हरिरावृतभद्राश्वकेतुमाल हिरण्यकर्णककुरुवर्षाख्यनववर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकपस्ति पुन्नागन्धर्वसौम्यवर्णभरताख्य नवकण्डानां मध्ये भरतखण्डे महासरोरुहाकार पञ्चाशत्कोटियोजनविस्तीर्ण भूमण्डले लक्षयोजनविस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवंती कुरुक्षेत्रो मध्यरेखापुरदिग्भागे मेरोर्दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले सकलदेवता सन्निधौ मनेकजन्मसु इह जन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु नगसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समुदितक्षगार्धं दशपूर्वेषां दशापरेषां मध्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामादपसङ्घात कालसूत्रादिदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरुलोके निवासित्यर्थं द्विगुणीकृत अग्निष्टोमतरात्राप्तो नियाम शान्तमण भजवे पुण्डरीकाश्वमेधादि यदकृतो पुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विधमोक्षफलसिद्ध्यर्थं श्रीविकनो मुनीन्द्रमतानुसारिभिः ऋग्वेदर्मन्वदशिष्टादिभिः दिव्यमहर्षिभिरुक्त गृह्यधर्मशास्त्र पुराणनिगसप्रतिपादकन्यादानकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सुदर्शनपाञ्चजन्यकौमोदकीनन्दकशारङ्गादि देवपञ्चायुधरस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकासगवच्छास्त्रोक्तमार्गेण आङ्गीर्षभारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्मुद भारद्वासगोत्रोद्भवस्य पंचव्यूहवेदेन प्रवर्तमानस्य परतत्त्वव्यूह अंतर्यामी अर्चावतारस्वरूपस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आङ्गीर्षभारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्मुद भारद्वासगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थले कारणभूतस्य श्री महाविष्णोः परवासुदेवशर्मणः पौत्राग आङ्गीर्षभारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्मुद भारद्वासगोत्रोद्भवस्य समस्तदेवता निकुटमकुटमनिगण विजृम्भित पादारविन्दस्य आच्चवद प्रद्युम्नावतारस्य श्री महाविष्णोः आदिनारायणशर्मणः पुत्राग आङ्गीर्षभारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्मुद भारद्वासगोत्रोद्भवाग भक्तलोक परिपालनाग किरीटहार केयूर दिव्याभरणभूषिताग
ಶ್ರೀವತ್ಸಾಂಕಿತವಕ್ಷಸ್ಕಾಗ ದಿವ್ಯಕೌಸ್ತುಭಾಲಂಕೃತಾಗ ದಿವ್ಯಪೀತಾಂಬರಧರಾಗ ದಿವ್ಯಮಾಲ್ಯೋಶೋಭಿತಾಗ ಪ್ರಪನ್ನಪಾರಿಜಾತಾಗ ನಿಜಾವತಾರಾಗ ಸ್ವರ್ಣಗರುಡವಾಹನಾರೂಢಾಗ ಅಚಿಂತ್ಯಾದ್ಭುತನಿತ್ಯಯೌವನ ಸ್ವಭಾವಲಾವಣ್ಯ ತೇಜೋರತ್ನಾಕರಾಗ ಸಕಲ ಶಾಖಾಧ್ಯಾಗಿನೋ ಅಖಿಲಲೋಕ ಪವಿತ್ರಗೋತ್ರಾಗ ಸುಡನಕ್ಷತ್ರೇ ಮಕರರಾಸೌ ಜಾತಾಗ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಸ್ವಾಮಿ ಪರಬ್ರಹ್ಮಣೇ ವರಾಗ ಭಾರ್ಗವಚ್ಯಮನಾಪ್ನುಮಾನ ಹರಿವೇದಲ ಪಂಚಾನುಷಯ ಪ್ರವರಾನ್ವಿತ ಭಾರ್ಗವಸಗೋತ್ರೋದ್ಭವೀಂ ಸರ್ವಾಲಂಕಾರವತೀಂ ಪ್ರಾತುನಾಂ ಸುರಾಂಗನಾ ಸಂಸೇವಿತವಾದಾರವಿಂದಾಂ ಶ್ರೀ ಮಹಾವಿಷ್ಣೋಃ ವಕ್ಷಸ್ಥಲನಿವಾಸಿನೀಂ ಆನಂದಗುಣಾತ್ಮಕಾಂ ಮೂಲಪ್ರಕೃತಿರೂಪಾಂ ಉತ್ತರಪುಳಿ ನಕ್ಷತ್ರೇ ಕನ್ಯಾರಾಸೌ ಜಾತಾಂ ಭೃಗೋಃ ಸಂಕಲ್ಪದನಕಾಂ ಶ್ರೀದೇವಿ ನಾಮ್ನಿವಾಂ ಕನ್ಯಾಂ ಪ್ರಣೀಮಹೇ ದಾಸ್ಯಾಮಿ ಕಾಶ್ಯಪಾವತ್ಸಾರಣೈದ್ರುತ್ತಗಾನುಷಯ ಪ್ರವರಾನ್ವಿತ ಕಾಶ್ಯಪಸಗೋತ್ರೋದ್ಭವೀಂ ಸರ್ವಾಲಂಕಾರವತೀಂ ಸಕಲಸುರಾಂಗನಾ ಸಂಸೇವಿತಪಾದಾರವಿಂದಾಂ ಶ್ರೀ ಮಹಾವಿಷ್ಣೋಃ ಅತ್ಯಂತ ಮನೋಹರೀಂ ಅತ್ಯಂತ ಸೌಂದರ್ಯವತೀಂ ಬಹುಶ್ಯಾಮಲಾಂಗೀ ರೇವತಿ ನಕ್ಷತ್ರೇ ಮೀನರಾಸೌ ಜಾತಾಂ ಕಶ್ಯಪ ಪ್ರಜಾಪತೆ ಸಂಕಲ್ಪಧನಕಾಂ ಭೂದೇವಿ ನಾಮ್ನಿವಾಂ ಕನ್ಯಾಂ ಪ್ರಣೀಮಹೇ ದಾಸ್ಯಾಮಿ ಕನ್ಯಾಂಗನಕ ಸಂಪನ್ನಾಂ ಗಣಕಾಭರಣೈರ್ಯುತಾಂ ದಾಸ್ಯಾಂ ಶ್ವೇತುಭ್ಯಂ ಬ್ರಹ್ಮಲೋಕಜಿಗೀಷಗ ಕನ್ಯಾಂ ಸಲಂಕೃತಾಂ ಸಾತ್ವೀಂ ಶ್ರೀರಾಗಸಮೇಧಸೆ ಯಥಾಹಂ ಪ್ರಗಚ್ಛಾಮಿ ಧರ್ಮಕಾಮಾರ್ಥಸಿದ್ಧಗೆ ವಿಶ್ವಂಬರಾ ಸರ್ವಭೂತಾ ಸಾಕ್ಷಿಣಃ ಸರ್ವದೇವತಾ ಇಮಾಂ ಕನ್ಯಾಂ ಪ್ರದಾಸ್ಯಾಮಿ ಪ್ರೀಣಾತ್ ಕಮಲಾಪತಿಃ ಕನ್ಯಾದಾನಮುಹೂರ್ತಸ್ಸ ಮುಹೂರ್ತೋऽस्तु
प्रजापतिस्सवगं राजानमसृजताम् तन्त्रगो वेदा अन्वसृज्यन्ताम् तान् हस्ते कुरुताम् अदः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि प्रजापतिस्सवगं राजानमसृजताम् तन्त्रगो वेदा अन्वसृज्यन्ताम् तान् हस्ते कुरुताम् अदः सीता सावित्री भूदेव्यै नमः माङ्गल्यधारणं करोमि माङ्गल्यधारणमुहूर्तः सममुहूर्तोऽस्तु ज्ञातगो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तभ्यञ्च संवधनात् तदग्नेरणुमण्डताम् इयन्नार्यपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम
तुभ्यं च संवहनात् तदग्नेरणुमण्यताम् इयन्नार्यबभ्रूते क्नौलाजानावन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा ओम भू स्वाहा ओम भव स्वाहा ओम शिव स्वाहा ओम भूर्भुवः स्वाहा अवितेरमग्रस्तादेवसविदप्रासाभिः प्राणानागम्य अस्यां शोधो श्री श्रीनिवासनः वैवाहिकमुपासनाग्नो अज होमां ते होष प्रायश्चित्तार्थं मतद्विष्णोदर्होष्ये हृदयमुन्यस्वान् स्वस्तिरमुन्यस्वान् देवसवितप्रसवान् वों मतो देवा अवन्तनागतो विष्णुर्विचक्रमे पृथिव्या सतता विस्वाहा इदं विष्णुर्विचक्रमे त्रेधानदते पदं समोणमस्य मागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः उदर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यति गतो वृतानि पस्पसे इन्द्रस्य गच्छस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः द्विजक्षरायुधग् स्वाहा सद्यप्रासो विपण्यवो जाग्रवाकं वस्समिन्धते विष्णोर्यत्परमं पदग् स्वाहा ओं भू स्वाहा ओं भुवः स्वाहा ओं शिव स्वाहा ओं भूर्भुवः स्वः स्वाहा अवितेरमग्रस्तादेवसविदप्रासाभिः प्राणानागम्य अस्यां शोधो श्री श्रीनिवासनः वैवाहिकमहोत्सकर्माङ्गमुपासनाग्नो क्रमसाद्गुण्यदुष्टादन्दमङ्गलिष्ये हृदयमुन्यस्वान् स्वस्तिरमुन्यस्वान् देवसविदप्रसवान् ओम उदस्सकर्मणोत्रिचब्दानि महाकरम् अग्नये स्वाहा अग्नये एन्नादाय स्वाहा अग्नयेन्नपदये स्वाहा प्रजापदये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टनमस्मै स्वाहा अग्नये सुष्टुकृते स्वाहा वास्तुपदे नमो वास्तुपदये स्वाहा इष्टेभ्यः स्वाहा मृदनिष्टेभ्यः स्वाहा भेदं दृष्टे स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा देवीभ्यः स्वाहा तनोभ्यः स्वाहा हृद्यै स्वाहा समृद्ध्यै स्वाहा समसमद्यै स्वाहा एतो औषधिमहि स्वाहा समृद्धसितेजोष्णमयिते स्वाहा यमस्यते मे मृत्योर्मे पाग स्वाहा मे पाग स्वाहा वायोर्दिमहि प्राणान्मे पाग स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाग स्वाहा ओम अग्निर्भुक्तग् स्वाहा वेदिर्भुक्तग् स्वाहा द्योर्भुक्तग् स्वाहा पृथिवीभुक्तग् स्वाहा अग्निर्जीर्णग् स्वाहा वेदिर्जीर्णग् स्वाहा द्योर्जीर्णग् स्वाहा पृथिवीजीर्णग् स्वाहा सप्तमे अग्ने समिधः सप्तजग्मा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सुधात्मा गदन्ते सप्तगो नीरा प्रणस्वा कृतेन स्वाहा ऋदानवित्ताननष्टभृतेन पूर्णमावतिञ्जुहागमनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्रागजहोमि स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो द्यौस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्तप्यन्ताम् देवताभ्यो नमः यथासुखं यथास्थं प्रतिष्ठापयामि सपनार्थं पवित्रं मे भूयाः पूर्णमस्य पूर्णं मे भूयाः सर्वं मे भूयाः अक्षरमक्षत्ये स्वामी अमे श्रेष्ठाः दक्षिणायां ऊर्ध्वायाम् अधरायां पश्चिमतः परयोपनगां दक्षिणद प्रजोपनगा उत्तरद प्रजोपनगा पश्चिमद विष्णु सदनमसि दक्षिणद विष्णु सदनमसि सुद्यन्तां देवसदनं भूतिस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत् आग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः त्रयाकुशं जमदग्ने कश्यपस्य त्रयाकुशं यद्देवानां त्रयाकुशं तन्मे अस्मत्त्रयाकुशं सतागासं भूतिस्मातेन लभतेन नित्यकं सर्वयज्ञकृतं भवेत् अग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः
त्रगाकुशं जमदग्ने कश्यपस्य त्रगाकुशं यद्देवानां त्रगाकुशं तन्मे अस्तु त्रगाकुशं दीर्घागुत्मागा बलागा दतागा तदञ्च वर्तते त्रगाकुशम् आपो कृष्णामघाप्रवस्थानभूतेघातना आपो जनयदाजनः यत्ते अग्ने तेजस्ते नाहं तेजस्वी भूयासं यत्ते अग्ने वर्चस्ते नाहं वर्चस्वी भूयासं यत्ते अग्ने हरस्ते नाहं हरस्वी भूयासं मयि मेधां मयि प्रजां मयि यज्ञस्तेजो ददामि मेधां मयि प्रजां श्रीकृष्णार्पणमस्तु परमे नमः सोमाय नमः पुनः पाद्यं पुनर्घ्यं पराचमनीयं समर्पयामि यथासकं यथास्थमधिष्ठापयामि सवनार्थं क्षेमाय पुनरागमनागच अन्ते नमः समर्पयामि अग्नये नमः आज्योपहारं समर्पयामि अग्नये नमः आयुज्योपगच्छ ब्रह्मार्पणमस्तु सर्वं श्री श्रीवनिला समेत श्री श्रीनिवासार्पणमस्तु
పెడమరలి నవ్వినే పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు సిగ్గుబడి పెండ్లి కూతురు పేరంటాండ్ల నడిమి పెండ్లి కూతురు విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు పిడిగిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ ఓ